श्रीगुरुभ्यो नमः। शिवज्ञानबोधोपन्यासः निगमज्ञानदेशिकविरचितः। எத்தனாவது பாடம் இன்னைக்கு? மூணாவதா? நேற்று பார்த்துட்டோம், இருந்தாலும் மறுபடியும் ஒரு தடவை சொல்கிறேன். द्वितीय सूत्रे तु हरस्य चेतनप्रपञ्चापेक्षया तिरोधानानुग्रहलक्षणकृत्यद्वयकारित्वं प्रतिपाद्यते. एवञ्च हरस्य कृत्यत्रयं पूर्वसूत्रेण प्रतिपादितम्, अवशिष्टकृत्यद्वयं तावत् अनेन सूत्रेण. एतत् कृत्यद्वयं किम् इत्युक्ते तिरोधानलक्षणं कृत्यम्, अनुग्रहलक्षणं कृत्यम् इत्युक्ते तिरोधानरूपम् एकं कृत्यम्, अनुग्रहरूपम् एकं कृत्यम्. तिरोधानं लक्षणं यस्य कृत्यस्य तत् कृत्यं तिरोधानलक्षणं, तिरोधानलक्षणकम् इत्यर्थः. तिरोधानरूपं तिरोधानात्मकम् अथवा तिरोधानं, भेदः नास्ति. परन्तु एतत् कृत्यद्वयं तावत् चेतनप्रपञ्चापेक्षया, एवञ्च इदानीं सकलजगत् सृष्टिस्थितिसंहारतिरोभावानुग्रहपञ्चकृत्यपरायणस्य इति वदामः किल. तत्र सकलजगद्विषये सृष्टिस्थितिसंहाररूप संहारकारणत्वं तावत् सृष्टिस्थितिसंहारकारणत्वं चेतनाचेतनप्रपञ्चनिरूपितं. तिरोधान अनुग्रहकारणत्वं तावत् केवलचेतनप्रपञ्चनिरूपितम् इति तथा भेदः विद्यते. तथा अनुग्रहः वा न, तर्हि तत्र वस्तुतः अस्मिन् सिद्धान्ते तिरोधानम् इत्यनेन किम् उच्यते इति पृष्टे भोक्तृत्वम् उच्यते. अनुग्रहः एवञ्च भुक्तिः तिरोधानं, मुक्तिः अनुग्रहः इति एवम् अत्र सृष्टिः क्रियते, स्थितिः अपि अस्ति, संहारः अपि अस्ति. एतत् सर्वं किं विषयकम् इत्युक्ते प्रपञ्चविषयकं, तनु करण भुवनविषयकं. भोगः तावत् आहारे सत्यपि यदि शिशोः आहारं प्रति रुचिः न स्यात् तर्हि भोगः नैव भवति. तर्हि रुचिः स्यात्, तदनन्तरं तावत् भोगे शरीरे शक्तिः स्यात्, एतत् सर्वं स्यात्. तादृशं भोक्तृत्वलक्षणं तिरोधानम् इति अस्माभिः दृष्टं. तर्हि भोक्तृत्वमेव तिरोधानं. मया कथं भोक्तृत्वं तिरोधानम्? अत्र सृष्टिशब्दस्य, स्थितिशब्दस्य, संहार अर्थस्य च विविधव्याख्यानानि क्रियन्ते तत्र. तद्वत् तिरोधानं किं नाम तिरोधानम् इति पृष्टे तत्र जन्मान्तरस्मृतिः अस्य न स्यात्. तत्र जन्मान्तरस्मृतिः यदि स्यात् तर्हि किं स्यात्? इदानीम् एतद् जन्मनि यद्यत् अनुभोक्तव्यं विद्यते तत्र स्पृहा न भवति, तत्र भोगः न भवति. कदाचित् शरीरे यः शिष्यः अस्ति सः शिष्यः जन्मान्तरे वैरिः कदाचित् तस्य स्मृतिः यदि अस्य आगच्छति तर्हि नैव पाठयामि अहम्. अतः तत्सर्वं तावत् तिरोधत्ते. तेन किं भवति? इदानीन्तन भोगे प्रवृत्तिः भवति इति तथा उच्यते. किं तत्र डमरोः जायते सृष्टिः अभयात् स्थितिरुच्यते, अग्नेस्तु प्रोक्तसंहारः तिरोधानं तु कुञ्चितात्. तिरोधानं करोति इत्युक्ते तत्र तत्र पादस्य अधः यः असुरः विद्यते तस्य अपस्मारः इति नाम. सः ऊर्ध्वम् आगन्तुं यतते, यतः तस्य शिरः एवम् उद्ग्रीवः सः भवेत्. परन्तु तस्य उदरे पादं निक्षिप्य नटराजः किं करोति? तं ततोपि अधः स्थापयति. तद्वदेव अस्माकं तत्र जन्मान्तर स्मृतयः आगच्छेयुः.
तेषां तिरोधानं करोति इति एकं तात्पर्यम्। अत्र भोक्तृत्वलक्षणम् इत्युक्ते भोक्तृत्वमेव तिरोधानम् इत्यर्थः अत्र। तथा भोगे प्रवृत्ति उत्पादनं तथा मया उक्तं। शब्दः तत्र कथं विद्यते इत्युक्ते भोक्तृत्वलक्षणतिरोधानम् इत्येव अस्ति। भोक्तृत्वं लक्षणं यस्य तत् भोक्तृत्वलक्षणम् इत्युक्ते भोक्तृत्वरूपं तिरोधानम्। एवञ्च तस्मिन् पशौ भोक्तृत्वम् अभिव्यनक्ति इति तात्पर्यं भवतु। इदानीं चेतनप्रपञ्चापेक्षया तिरोधानानुग्रहलक्षणकृत्यद्वयकारित्वं प्रतिपाद्यते। अन्यः सन् व्याप्तितः अनन्यः कर्ता कर्मानुसारतः करोति संसृतिं पुंसाम् आज्ञया समवेतया इति अस्ति। अत्र पूर्वसूत्रेण जगतः कर्ता कश्चन विद्यते इति कर्तृत्वं साधितम्। एवञ्च पूर्वसूत्रेण कर्ता इति यः सिद्धः सः कर्ता कथमस्ति? अन्यः अस्ति। अन्यः सन् पुनः कथम् अस्ति? व्याप्तितः अनन्यः अपि। एवञ्च एक एव कर्ता अन्योपि भवति, स एव कर्ता अनन्योपि भवति इत्युक्ते तत्र निरूपकभेदमाश्रित्य तत्र अन्यत्वमपि साधयितुं शक्नुमः। अन्यते निरूपकमाश्रित्य अनन्यत्वमपि साधयितुं शक्नुमः। प्रकारान्तरेण अन्यत्वम्, इतरप्रकारेण अनन्यत्वम् इति। तत् किम् इति व्याख्यायां पश्यामः। अन्यः सन् व्याप्तितः अनन्यः अपि सन् सः कर्ता कर्मानुसारतः संसृतिं पुंसां संसृतिं करोति समवेतया आज्ञया। किं मया नोट्स् लिखितम् अत्र कर्तुः अन्यत्वमपि अस्ति इति अत्र निर्दिष्टम्, अनन्यत्वमपि अस्ति, कर्मानुसारित्वं कर्मानुसारेण कर्तृत्वम् अस्ति, स्वतन्त्रकर्तृत्वं नास्ति इति एतत् नैर्घृण्यमिति सर्वदर्शनसङ्ग्रहकारे उक्तं किल। तदनन्तरम् आज्ञाकरणकत्वं, आज्ञां करणत्वेन आश्रित्य एव एतत् करोति इति तदेव आज्ञाशक्तिः एव। आज्ञायाः समवेतत्वम्, आज्ञा च आज्ञाशक्तिः च ईश्वरेण साकं समवायसम्बन्धि इति सः विषयः अत्र प्रतिपाद्यते इति पञ्चविधेयानि इत्युक्ते अप्राप्तविषयाः एते पञ्च। अचेतनव्यावृत्तये तदनन्तरं पुंसाम् इति शब्दप्रयोगः अचेतनानां विषये तावत् तिरोधानस्य अनुग्रहस्य च अप्रसक्तिः इति तदर्थं पुंसाम् इति शब्दः प्रयुक्तः। अन्यः सन् व्याप्तितो नन्यः कर्ता कर्मानुसारतः करोति संसृतिं पुंसाम् आज्ञया समवेतया। तदनन्तरम् अन्यत्वं पाशनिरूपितपतिनिष्ठम् अन्यत्वम् इत्युक्ते पाशापेक्षया अन्यत्वम्। अनन्यत्वं तावत् पतिनिरूपितं पतिनिष्ठमेव इति भाति इति लिखितवान्। इत्युक्ते किम् उक्तं ह्यः का इत्यत्र दृष्टान्ते विचारः कृतः। तेन तत्र किम् उक्तं, का इत्यत्र यः अकारः सः शुद्ध अकारः यथा एकमात्रिकः तद्वत् का इत्यनेन संसृष्टः अयम् अकारः, संसृष्टः इति न संसृष्टः वा संसर्गं प्राप्तः भवतु, सम्बद्धः अकारः सोऽपि अकारसम्बन्धेन अविकृतः विद्यते। तदेव विषयः। पाशेन साकम् ईश्वरस्य सम्बन्धः अस्ति इति कारणात् ईश्वरोऽपि पशुः भवति वा इति चेत् न भवति इति किमिव इति पृष्ठे दृष्टान्तः कः इति। लोके ककारः कः इत्यत्र विद्यमान अकारः इव। तत्र शास्त्रकाराः किं कुर्वन्ति इत्युक्ते तत्र नूतन प्रमाणान्तरेण अज्ञातान् विषयान् शास्त्रकाराः शास्त्रद्वारा बोधयन्ति। तदर्थं कमपि दृष्टान्तं प्रदर्शयति, किमपि प्रमाणं प्रदर्शयति, तावदेव। इदानीं यदा किञ्चित् प्रमाणं बोद्धव्यं विद्यते तदानीं दृष्टान्तद्वारा प्रमाणसिद्धम् अर्थं बोधयन्ति, तावदेव। यतः प्रमाणं विद्यते
प्रमाणेन यः अर्थः सिद्धः सः लोके अविद्यमानः अर्थः इत्युक्ते तदर्थं लोके विद्यमानदृष्टान्तः कश्चन प्रदर्शनीयः। कः इत्युक्ते इदानीं विजातीयेन पदार्थेन विजातीयेन केनचित् सम्बद्धः कश्चन विजातीयधर्मेण आक्रान्तः भवति, विजातीयधर्मेण विकृतः भवति इति लोके दृश्यते। किमिव इत्युक्ते इदानीम् एकः पदार्थः विद्यते, सः श्वेतवर्णः विद्यते। इदानीं वस्त्रं विद्यते, वस्त्रे तावत् श्वेतवर्णः एव विद्यते, परन्तु वस्त्रस्य कुङ्कुमेन साकं यदा सम्बन्धः तदानीं कुङ्कुमनिष्ठरक्तवर्णेन श्वेतवर्णः अपि पटः रक्तवर्णः भवति। एवमेव लोके दृष्टान्तः बहुत्र विद्यते। तर्हि पतिः पशुना साकम् अथवा पाशेन साकं यदि सम्बद्धः विद्यते तर्हि पशुधर्माः तत्र सङ्क्रान्ताः भवेयुः, अथवा पशुधर्मेण तत्र कश्चन विकारः भवति। कुत्र? पत्याम् इति प्रश्ने तथा न यथा वाक् इदानीं तावत् वस्त्रकुङ्कुमदृष्टान्तः प्रदर्शितः, ककाररूपं कः इति दृष्टान्तं प्रदर्शयामि इति अन्यस्सन् अन्यस्व्याप्तितः अनन्यः। यद्यपि सम्बन्धः व्याप्तितः अनन्यः इत्युक्ते व्याप्तौ सत्यामपि अनन्यः इत्यत्र अनन्यत्वं किं निरूपितम् इत्युक्ते ककारनिरूपित अनन्यत्वम् इति न वक्तव्यम्। अकारापेक्षया अनन्यत्वम् इति तथा स्वीकृते कः इत्यत्र अकारः कसदृशः भवति इति स्यात्, तथा न शुद्ध अकारेण साकम्। अतः एवम् अन्यस्सन् इत्युक्ते ककारापेक्षया अन्यस्सन् ककारेण सम्बन्धे सत्यपि अनन्यः शुद्ध अकारापेक्षया अनन्यः भवति, अविकृतः भवति इति अयमर्थः भाति। परन्तु व्याख्यानशैली तावत् प्रथमम् अन्यथा विद्यते, अधः अन्यथा विद्यते। प्रथमम् इत्युक्ते इदानीं कः इति उदाहृत्य तथा अस्ति, अधः तावत् किञ्चित् वैलक्षण्यम् अनुभूयते। मया किम् अत्र अन्यत्वं पाशनिरूपितपतिनिष्ठं, सत्यं वा? इत्युक्ते पाशापेक्षया अन्यत्वं, पतिनिष्ठम् अन्यत्वं, पाशापेक्षया अन्यत्वम्, अनन्यत्वं तावत् पतिनिरूपितं पतिनिष्ठमेव इति भाति। अन्यस्य अनन्यतया प्रतीयमानत्वे दृष्टान्तः कः इति। अन्यस्य इत्युक्ते वस्तुतः ककारापेक्षया अन्यस्य अनन्यतया प्रतीयमानत्वं तावत् अकारापेक्षया अनन्यतया प्रतीयमानत्वे एवञ्च विरोधाभासालङ्कारः इव अस्ति। भवतु इदानीं मम व्याख्यानं ग्रन्थरीत्या पश्यामः। अन्यस्सन् इति अभिन्नतया प्रतीयमानः इदानीं तत्र किं प्रतीतिं स्वीकृत्य पंक्ति किं समन्वयः कर्तव्यः। इदानीं तत्र शुद्धः यः आकारः तेन तन्निरूपितम् अनन्यत्वं न स्वीक्रियते, प्रतीतौ अनन्यत्वं दृश्यते, प्रतीत सत्यं, वास्तविकम् अनन्यत्वं नास्ति। अभिन्नतया प्रतीयमानः इत्युक्ते इदानीं ककारापेक्षया अभिन्नतया प्रतीयमानः तदेव किल? एवं प्रतीयमान ककारापेक्षया ककारापेक्षया ककारम् आदाय यदि पश्यामः तर्हि प्रतीतौ ककारापेक्षया अभिन्नत्वं विद्यते। प्रतीति विषयः कः इत्युक्ते ककारापेक्षया अभिन्नत्वं विद्यते किल, तदेव प्रतीति विषयः। परन्तु अकारापेक्षया यदि स्वीकुर्मः तर्हि तद् यथार्थं वस्तुस्थितिः एव। अवगतं वा? प्रतीतिः अपि तथा अस्ति, वस्तुस्थितिः अपि तथा एव अस्ति। सत्यं वा? क्लेशः नास्ति किल?
वस्तुस्थितिः इत्युक्ते शुद्ध अकारापेक्षया शुद्ध अकारापेक्षया तद् वास्तविकं प्रतीतौ सत्यपि तत् वास्तविकम् एवञ्च ककारमादाय यदि पश्यामः तदानीं प्रतीति विषयत्वे एव अनन्य वस्तुतः तावत् अन्यः एव इति व्याख्या तत्त्वम् शुद्ध अकारापेक्षया यदि विचारयामः तर्हि तावत् अत्र वस्तुतः शुद्ध अकारनिरूपित किम् अनन्यत्वमेव अस्ति तदेव प्रतीतावपि विषयः अस्ति क्लेशः अभिन्नतया प्रतीयमानः कमा इत्युक्ते कः इत्यत्र हि व्यञ्जने इति विद्यते तदेव तत्र व्यञ्जने प्रतीयमानः इत्युक्ते व्यञ्जनेन साकं प्रतीयमानः 58 प्रतीयमाने व्यञ्जने प्रतीयमाने अकारः व्यञ्जने प्रतीयमानः तदेव साधु इति भाति व्यञ्जने इत्युक्ते व्यञ्जने अकारः नास्ति व्यञ्जनेन साकम् अकारः विद्यते परन्तु प्रतीतिः तावत् व्यञ्जनम् इत्येव प्रतीतिः विद्यते इत्युक्ते ककार अकारयोः सहितयोः व्यञ्जनत्वेन प्रतीतिः विद्यते व्यञ्जने प्रतीयमानः अकारः केवल अकारवत् इत्युक्ते इदानीं पश्यतु शुद्ध अकारः गृह्यते केवल अकारवत् एकमात्रकः एव प्रतीयते व्यञ्जनयोगे नाधिकमात्रकः तर्हि किम् अभिन्नतया प्रतीयमानः इत्युक्ते शुद्ध अकारापेक्षया भिन्नतया प्रतीयमानः इत्येव अर्थः स्वीकर्तव्यः एवं शिवोऽपि अणुषु इति विद्यते एवञ्च अणुत्वेन अस्माभिः प्रतीतिविषयः यः विद्यते तत्र तावत् शिवोऽपि अस्ति तथापि अणुरित्येव प्रतीतिः विद्यते ककारविषये यथा अणुषु तदभिन्नत्वेनैव प्रतीयते इत्यत्र अन्वभिन्नत्वेन इति स्वीक्रियते अन्वभिन्नत्वेन प्रतीतिविषयत्वं स्यात् वस्तुतः तावत् अन्वभिन्नत्वेन अभिन्नः नास्ति अन्वपेक्षया भिन्नः एव अनुशब्देन अत्र जीवः पशुः सत्यम् पाशापेक्षया भिन्नत्वमस्ति पश्वपेक्षया भिन्नत्वमस्ति वस्तुतः अत एव पतिः पशुः पाशः इति त्रयः पदार्थाः सन्ति किल त्रयः पदार्थाः इत्युक्ते परस्परनिरूपितभेदः परस्पर स्यात् किल मोक्षावस्थायां तु अनन्यत्वम् अय्य भेदः तदापि अस्ति अस्मिन् तदापि भेदः तदानीमपि अयं तावत् तदनुग्रहेण मुक्तः सः तावत् स्वतन्त्रमुक्तः इति स्वतन्त्रमुक्तत्वम् ईश्वरे स्यात् ईश्वरानुग्रहमुक्तत्वं जीवे स्यात् तादृशभेदः अवश्यं स्यात् तदनुग्रहेण एव सः सर्वं कर्तुं शक्नोति परन्तु मोक्षावस्थायां तावत् किमपि न करोति ईश्वरतुल्यः विद्यते कार्यं न करोति तावदेव IAS मध्ये तावत् IAS परीक्षां कश्चन लिखित्वा उत्तीर्णः इदानीं सः IAS विद्यते अन्यः कश्चन तावत् IAS परीक्षाम् उत्तीर्य कार्यं कुर्वन् अस्ति यः कार्यं कुर्वन् अस्ति तस्य ये अधिकाराः सन्ति ते सर्वेपि अधिकाराः यः केवलम् उत्तीर्णवान् IAS परीक्षां तस्यापि सन्ति परन्तु अस्य असैन्मेण्ट् जातम् एतत् कुरु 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 इति सर्वकारद्वारा असैन्मेण्ट् जातं विद्यते सः कार्यं करोति यः उत्तीर्णः योग्यतायां सत्यामपि असैन्मेण्ट् न जातम् इति कृत्वा कार्यं किमपि न करोति तद्वत् यः IAS कार्यं कुर्वन् अस्ति तत्सदृशः ईश्वरः अन्यः कश्चन यद्यपि IAS तथापि किमपि कार्यं न करोति इत्युक्ते तत्सदृशः मुक्तात्मा सर्वेपि मुक्तात्मानः एवमेव अवगतं वा ईश्वरः किं कर्तुं तं यः योग्यः विद्यते तं तावत् कार्यान्तरं कर्तुं प्रेरयितुं शक्नोति करोति तथा मुक्तात्मनां तावत् केवलं तथैव अवस्थितिः वैष्णवसम्प्रदाये तावत् तत्रापि परिचर्यादिकं कुर्वन्नेव अस्ति
अत्र परिचर्यादिकं कुर्वन् अस्ति इति स्पष्टता नास्ति अस्माकं सिद्धान्ते। लयस्तत्तुल्ययोग्यता तावत् तत्तुल्ययोग्यता जाता, तत्तुल्ययोग्यता तावत् अभिव्यक्ता तावत्। तदनन्तरं किमपि न करोति, उत्सवं करोति, पूजां करोति इत्यादिकं नास्ति तत्र। तत् कदा इत्युक्ते उत्सवपूजादिकम् इदानीं तावत् अनन्तादीनामेव तत्कार्यं भवति। इदानीम् अनन्ताद्यपेक्षया उपरितनस्थितिः इदानीं एवं शिवोऽपि अनुषु तदभिन्नत्वेन इत्यत्र तच्छब्देन पतिः ग्राह्यः। अन्यथा किं भवति, अनुषु तदभिन्नत्वेनैव प्रतीयते इत्यर्थः। इत्युक्ते केवलं प्रतीतिविषयत्वमेव इति पक्षे अन्वपेक्षया अभिन्नत्वेन प्रतीयते। यद्यपि एकैकस्मिन् अपि पशौ ईश्वरः अन्तर्यामित्वेन अस्ति, परन्तु तादृश ईश्वरः पत्यपेक्षया अनन्यत्वेन एव प्रतीतिविषयः भवति। इत्युक्ते लोकः अन्तर्यामिनं न जानाति इति तथा। तद्भिन्नत्वेन इत्यत्र तच्छब्देन यदि तावत् शुद्धम् ईश्वरं स्वीकुर्मः, तदानीं तावत् यद्यपि पशुसम्बन्धः अस्ति तथापि तदेव साधु। किं कारणं, दृष्टान्तः तथा एव अस्ति, ककारदृष्टान्तः। अत एव मया किम् उक्तं, तत्र का इत्यत्र दृष्टान्तदार्ष्टान्तिक असामञ्जस्यं प्रतीयते। அது ரொம்ப ஃபுல்லாக வரலன்னு ஒரு இதெல்லாம் தான் நான் சொன்னேன். அடிக்கடி மீட்டிங்கில் என்ன சொல்கிறதுன்னா, பட்டன பாட்டன இதில் பரம்பரையில் வந்தால் தான் கிரந்தம் பரிஷ்காரம் ஆகும். மீட்டிங்கில் பேசும்போது என்ன பண்ணுவோம், இது ஒரு மாதிரி கஞ்சி, இது இன்னும் கரெக்டாக சரியானது, ஒரு மாதிரி தாத்பரியார்த்தத்தை சொல்லிட்டு போயிட்டே இருந்துருவோம். அது அப்போ தான் கிரந்தம் பரிஷ்காரம் ஆகும். அதுதான் நான் அடிக்கடி மீட்டிங்கில் சொல்லுவேன். அதுதான் ஏகா அயம் அந்யஸ்ஸன்னேவ கேவலஸ்வரூபவ்யஞ்சனः पृथग्भावेन प्रतीयमानः सन्नेव। इत्युक्ते एतावत् पर्यन्तम् अनन्यशब्दस्य अर्थः एतावत् पर्यन्तं विवृतः। इदानीम् अन्यः इति शब्दस्य विवरणम्। अयम् अन्यस्सन्नेव व्याप्त्या अनन्यः भवति इति वाक्ये विद्यते। तर्हि व्याप्त्या इति पदस्य अनन्यः इत्यत्र अन्वयः, न तु अन्यः इत्यत्र। अवगतं वा? व्याप्त्या अन्यस्सन् इति न, व्याप्त्या इति पदार्थस्य तावत् कुत्र अन्वयः, अनन्यस्सन् इत्यत्र एव अन्वयः। तच्च एतावत्पर्यन्तम् उपरि न व्याख्यातम्। उपरि तावत् अनन्यशब्दार्थः एव व्याख्यातः, तथापि तत्र व्याप्त्या इति पदग्रहणं न कृतं। तत् समाप्य अन्यशब्दस्य व्याख्या यदा क्रियते तदानीं व्याप्त्या अनन्यः इति विवृणोति। पश्यतु, व्याप्तिः नाम कः सम्बन्धः। व्याप्त्या अनन्यः इत्युक्ते अनन्यत्वं प्रति व्याप्तिः हेतुः इति स्यात्, तृतीया विद्यते। व्याप्त्या अनन्यः इत्युक्ते पतिनिष्ठ अनन्यत्वं प्रति व्याप्तिः हेतुत्वेन विद्यते इति स्यात्। तर्हि सम्बन्धेन अनन्यः विद्यते इत्युक्ते सम्बन्धः कस्य, ककारस्य अकारस्य च सम्बन्धः। एवञ्च सम्बन्धस्य विद्यमानत्वात् ककारापेक्षया अयम् अकारः अनन्यः भवति। वस्तुतः अनन्यत्वं नास्ति किल इति पृष्टे अनन्यत्वेन प्रतीतिविषयत्वं भवति इति वक्तव्यम्। यदि एवम् अर्थः वर्ण्यते तर्हि ककारः इत्यत्र अकारः आ इत्यत्र यथा एकमात्रिकः तद्वदेव अयमपि एकमात्रिकः न विकारः इति विवरणं तावत् असङ्गतं। अवगतं वा? अनन्यत्वमपि व्याप्त्या इत्यत्र व्याप्तिः ककारेण साकम् अकारस्य व्याप्तिः।
व्याप्त्या अयम् अकारः अनन्यः इत्युक्ते ककारेण साकं व्याप्तौ सत्यामपि अयं व्याप्तौ सत्यामपि इत्यपि मास्तु व्याप्तेः सत्त्वात् ककारापेक्षया अनन्यः भवति। वस्तुतः अनन्यः नास्ति इत्युक्ते प्रतीतिविषयः भवति। तद्वत् ईश्वरः सर्वेषु अपि पशुषु अणुषु अन्तर्भूतः, तथापि लोकः अन्तर्भूतम् ईश्वरं न जानाति, परन्तु अन्तर्यामि विशिष्टं पशुं पशुत्वेन एव गृह्णाति। तथा ईश्वरः व्याप्त्या अनन्यः भवति इति। तर्हि का इत्यत्र यथा वा शुद्धः तद्वत् इति तथा व्याख्यानम् अनुचितम्। अतएव पूर्व अनुच्छेदस्य पश्चात् विद्यमानस्य अनुच्छेदद्वयस्य च अत्यन्तं सङ्गतिः न भवति इति मया उक्तं। पुनः अपि किञ्चित् कश्चन परिष्कारः अपेक्ष्यते। भवतु अयम् अन्यस्सन्नेव केवलस्वरूपव्यञ्जनः इत्युक्ते केवलस्वरूपव्यञ्जनः इत्यत्र पशुस्वरूपं व्यञ्जयति अयम् ईश्वरः। ह्यः तावत् व्यञ्जनः इत्यस्य एवम् अर्थः न व्याख्यातः। इदानीम् अहं वदामि केवलस्वरूपव्यञ्जनः इत्युक्ते पशुस्वरूपं पशुना साकं सम्बन्ध्य पशुस्वरूपं व्यञ्जयति। अतः पशुस्वरूपव्यञ्जनः केवलस्वरूपव्यञ्जनः अयम् अन्यस्सन्नेव पश्वपेक्षया अन्यस्सन्नेव। अन्यः नाम केवलस्वरूपव्यञ्जनः सन्नेव तस्य कः अर्थः? पृथग्भावेन प्रतीयमानः सन्नेव। पृथग्भावेन प्रतीयमानः सन्नेव व्याप्त्या अनन्यः भवति। इतः पूर्वं तावत् व्याप्तौ सत्यामपि शुद्धापेक्षया अनन्यः इति उक्तम्। इदानीं किम् उक्तं? व्याप्त्या एव हेतुना सम्बन्धेन एव हेतुना लोकः तदपेक्षया अन्यत्वेन न गृह्णाति इतिवत् अस्ति। अवगतं वा? இந்த வரிக்கு சொல்றேன் நான். अयम् अन्यस्सन्नेव केवलस्वरूपव्यञ्जनः सन्नेव इत्युक्ते पृथग्भावेन प्रतीयमानः सन्नेव। कः ईश्वरः पृथग्भावेन प्रतीयमानः सन्नेव इत्युक्ते अयं कः ग्राह्यः अन्यः इति तावत् शुद्धः विद्यते किल, सः पश्वपेक्षया अन्यः तथापि व्याप्त्या अनन्यः भवति। एवं च पिण्डीभूय किं स्वीकर्तव्यम् इत्युक्ते ईश्वरः पश्वपेक्षया भिन्नः तथापि पशुषु अन्तर्यामी विद्यते। अन्तर्यामिनम् ईश्वरम् ईश्वरत्वेन न जानाति लोकः। पशुना साकं सम्बद्धः विद्यते अन्तर्यामी इति कृत्वा पशुत्वेनैव अनन्यं गृह्णाति। अन्यशब्देन शुद्धः ग्राह्यः, अनन्यशब्देन एवं ग्राह्यः। एवम् एव अनन्यशब्दस्य व्याख्यानं तावत् तस्य अकारापेक्षया अयम् अनन्यः इति कथनापेक्षया व्याप्त्या यद्यपि अनन्यः वस्तुतः सः अन्यः। संगतं वा? व्याप्त्या यद्यपि अनन्यः तथापि शुद्ध ईश्वरापेक्षया अन्तर्यामी अनन्यः एव विकारं न प्राप्नोति इति तात्पर्यम्। तादृशः कर्ता पुंसां सकल प्रलयाकल विज्ञानाकल भेदभिन्नानाम् अणूनां पशूनां संस्मृतिं संसृतिः इत्युक्ते सृष्टिः। किं संसृतिः नाम का? भोक्तृत्वलक्षणतिरोधानं तद्वत् मलत्रयमोचनलक्षणम् अनुग्रहं च। अत्र संसृतिशब्देन
एतदुभयं ग्राह्यं वस्तुतः संसृतिः इत्यनेन भुक्तिः ग्राह्या भुक्तिः किं रूपा इति पृष्टे भोक्तृत्वलक्षणं तिरोधानमेव अत्र भुक्तिः तत्र संसृतिशब्दः भुक्तिपरः मुक्तेः अपि उपलक्षणं तर्हि मुक्तिमपि करोति मुक्तिः किं रूपा इत्युक्ते मलत्रयमोचनलक्षण अनुग्रहः च करोति साक्षात् न करोति स्वेच्छया न करोति अपि तु सहकारिकारणेन करोति सहकारिकारणं किम् ईश्वरः करोति ईश्वरः तिरोधानम् इति कर्म यथा वा पाचकः पाकं करोति तद्वत् ईश्वरः तिरोधानं करोति अनुग्रहं च करोति पाचकस्य यथा वा सहकारिकारणानि सन्ति तद्वत् ईश्वरस्यापि सहकारिकारणं किम् इत्युक्ते अनेन पुंसा अथवा येभिः पशुभिः यानि यानि कर्माणि जन्मान्तरेषु अर्जितानि तानि कर्माणि सहकारिकारणत्वेन गृहीत्वा ईश्वरः करोति सहकारिकारणम् उक्तं करणं किम् इत्युक्ते स्वसमवेतशक्तिः एव करणम् अवगतं वा कर्मरूपसहकारिकारणेन आज्ञापरपर्याय स्वसमवेतचिच्छक्तिरूपकरणेन च तर्हि चिच्छक्तिः इति या उच्यते सा तावत् स्वसमवेता ईश्वरेण समवेता अवगतं वा ईश्वरेण समवेता अस्ति तत्र शैवपरिभाषायां चिच्छक्तिः इति चित् नाम चेतनः तन्निष्ठा काचन शक्तिः इति बहुवारम् अस्माभिः दृष्टं परन्तु अन्यत्र किम् उपरि किम् आगच्छति इत्युक्ते दृशोर्दर्शयिता तस्य दर्शयिता शिवः इति आगच्छति दृशोर्दर्शयिता चात्मा तस्य दर्शयिता शिवः कुर्यादात्मोपकारके इति अस्ति एवं च चिच्छक्तिः इति यद् आत्मनिष्ठा शक्तिः इति वदामः किल तामपि शक्तिम् ईश्वरशक्तिः प्रेरयति अतः चिच्छक्तिः इति शब्देन ईश्वरशक्तिम् यदि स्वीकुर्मः तदेव अन्तिमं शुद्धं लोके तावत् अस्माभिः परिभाषायां तत्र कुत्रापि चिच्छब्देन पशुः ग्राह्यः इति व्याख्यायां विद्यते वा तत्र नास्ति किल केवलं चिच्छक्तिः शब्दः तदेव पशूनां ज्ञानं भवति तदेव एवं च चिच्छक्तिः तावत् पशुसमवेता चिच्छक्तिः न अपि तु ईश्वरपतिसमवेता चिच्छक्तिः इति स्वीकर्तव्यं परिभाषायां तदेव वक्तव्यम् आरम्भकाले वयं चिच्छक्तिः इति आत्मनिष्ठां शक्तिं वयं वदामः आत्मनिष्ठामपि शक्तिं कः प्रेरयति इति पृष्टे ईश्वरचिच्छक्तिः एव प्रेरयति इदानीम् उक्तवान् किल दृशोर्दर्शयिता चात्मा तस्य दर्शयिता शिवः तस्मात् कुर्यात् अत्रैव आगच्छति कुर्यादात्मोपकारके इति आगच्छति इदानीं पश्यतु दृष्टिः अस्ति इत्युक्ते चक्षुरिन्द्रियं विद्यते समीचीनम् इन्द्रियं विद्यते तथापि चक्षुरिन्द्रियं स्वतः किमपि न गृह्णाति यावत्पर्यन्तम् आत्मा मनसा संयुज्यते मनः इन्द्रियेण इति आत्मनः मनोद्वारा चक्षुरिन्द्रियेण यदा सम्बन्धः आत्मा यदा चक्षुरिन्द्रियं प्रेरयति तदानीमेव चक्षुरिन्द्रियं पुरतः विद्यमानं वस्तु गृह्णीयात् एवञ्च दृशोः चक्षुरिन्द्रिययोः अपि दर्शयिता कः इत्युक्ते आत्मनः अपि दर्शयिता कः इत्युक्ते ईश्वरः तर्हि किं जातम् ईश्वरः स्वयं किमपि न करोति स्वनिष्ठचिच्छक्तिद्वारा एव करोति एवञ्च तत्र ईश्वरसमवेतचिच्छक्तिरेव जीवनिष्ठप्रमां प्रति करणं भवति अवगतं वा इत्युक्ते ईश्वरः अन्तर्यामित्वेन स्थित्वा तत्र विद्यमानां शक्तिं प्रेरयति
शक्तिं प्रेरयति न, शक्तिद्वारा सर्वं शक्तिं प्रेरयति इत्युक्ते प्रेरणा अपि चिच्छक्तिरूपा एव। ईश्वरः इति कश्चन आश्रयत्वेन कश्चन पदार्थः अङ्गीक्रियते तावदेव। यतः शक्तिः, प्रेरणा, करुणा, अनुग्रहः, ईश्वरव्यापारः सर्वमपि किं सर्वं शक्तिमयमेव वस्तुतः। सर्वस्यापि शक्तेः, सर्वस्याः अपि शक्तेः आश्रयः कश्चन अङ्गीकर्तव्यः। आश्रयं विना शक्तिः स्वतः न तिष्ठति इति कारणात् स एव आश्रयः शिवः। तस्य एव आराधनां कुर्याम् इति अस्माकं सम्प्रदायः। ननु ईश्वरः शक्तिं विना किमपि न करोति। ईश्वरः यदि किमपि करोति तर्हि करणं किञ्चित् अवश्यम् अपेक्षते। तच्च करणं किं शक्तिरेव। अनुग्रहः वा भवतु, करुणा वा भवतु, दीक्षा किमपि भवतु, सर्वं किं शक्तिद्वारा एव। तर्हि शक्तिरेव किल, तर्हि शक्तेः उपासना कर्तव्या इति शाक्तानां सम्प्रदायः। तावदेव कस्य केवलम् आश्रयत्वेन अस्ति। सर्वं कार्यम् अनेनैव सिद्ध्यते, तर्हि तस्यैव मुख्यत्वम्। आश्रयः शिवः एव किल, आश्रयः शिवः। तथा यद्यपि आश्रयः किमपि स्वेच्छया न करोति, धर्मद्वारा एव। तर्हि धर्माः एव शक्तिः, धर्मः नाम शक्तिः एव तेषां मुख्यत्वम् इति। सा च शक्तित्वेन, स च धर्मः शक्तित्वेन गृहीतः इति कारणात् तस्य धर्मस्य, तस्याः शक्तेः उपासना शाक्तस्य शैवस्य च मुख्यः भेदः। तदनन्तरं तावत् ईश्वरः इति यः आश्रयः, तस्य एव पुंस्त्वेन शास्त्रैः किं बोधनं। शक्तिः इति या निर्दिष्टा तस्याः स्त्रीत्वेन बोधनं, तस्याः स्वरूपादिकम्, ईश्वरस्य स्वरूपादिकं, तस्य पूजा इत्यादिकम् एवं भिद्यते। अत्र तावत् ईश्वरः प्रधानः, अप्रधानतया शक्तिः अपि पूज्यते। तत्र शक्तिः प्रधाना, तदङ्गत्वेन तदनुषङ्गतया ईश्वरः पूज्यते। ईश्वरस्यापि पूजा भवति, परिवारे एव ईश्वरस्य पूजा, तावान् भेदः। कर्मरूपसहकारिकारणेन एवञ्च चिच्छक्तिः कथमस्ति, ईश्वरसमवेता अस्ति, तस्याः आज्ञा इति इत्युक्ते ईश्वर आज्ञा एव शक्तिः। पश्यतु, ईश्वरः इच्छति, इच्छा एव शक्तिः। ईश्वरः करोति, क्रिया एव शक्तिः। ईश्वरः जानाति, ज्ञानमेव शक्तिः। तर्हि किं जातम्, ईश्वरः इति कश्चन पदार्थः सर्वस्यापि आश्रयत्वेन अङ्गीक्रियते। ज्ञानं वा भवतु, क्रिया वा भवतु, इच्छा वा भवतु, अन्यत् किम्, ईश्वरस्य आज्ञा, सापि किं शक्तिः एव। एव आज्ञापरपर्याय स्वसमवेत चिच्छक्तिरूपकरणेन च करोति। किं करोति, तिरोधानम् अनुग्रहं च करोति। तिरोधानं किं, भोक्तृत्वलक्षणं। तच्च किम् इत्युक्ते भुक्तिः एव। किं नाम भोक्तृत्वं, भुक्तिः एव। मुक्तिं च प्रयच्छति इत्यर्थः। एवं च व्याप्तितः अनन्यस्सन्, इदानीम् अन्वयक्रमे व्याप्तितः अनन्यस्सन् अन्यः कर्ता इत्युक्ते कः अभिप्रायः, तत्र ईश्वरं कथं जानाति लोकः, कम् ईश्वरं, पशुषु अन्तर्यामिनम् ईश्वरं लोकः कथं जानाति इत्युक्ते पश्वपेक्षया अभिन्नत्वेन एव जानाति। तर्हि पश्वपेक्षया यदि अभिन्नत्वेन जानाति तर्हि पशुनिष्ठपशुत्वम् अत्र तत्र सङ्क्रामेद्वा इति पृष्टे न, अन्यः एव। तत्र उदाहरणम्। एवञ्च अन्यत्वम् इति विद्यते। व्याप्त्या अनन्यत्वे सति अन्यत्वं कथं वा सिद्ध्यति इति प्रश्ने तस्मिन् सन्दर्भे कः इति उदाहरणं। कः इत्यत्र
कः इत्युक्ते अयं कः व्यञ्जनवर्णः व्यञ्जनत्वेनैव सर्वोऽपि लोकः चिन्तयति तत्र अकारः विद्यते इति लोकः विविच्य न जानाति तत्र अकारः कथमस्ति व्यञ्जनेन ककारेण सह व्याप्तिं प्राप्य व्याप्तः अस्ति व्याप्तिं प्राप्तः अथवा व्याप्तः अस्ति तथा एवं च सम्बन्धम् आधारीकृत्य यदि पश्यामः व्याप्त्या यदि पश्यामः तर्हि तावत् सः पशुः एव पशुः भवति वा ननु प्रतीतौ पशुः भवति वास्तविकं भवतु यदि व्याप्तिः तर्हि तत्र पशुत्वं सङ्क्रमते किल इति पृष्टे अनन्यत्वं कः इव स एव ककारः गृह्यते तत्र विद्यमानः अकारः तदकार एवं च किं जातम् अनन्यः इति शब्दस्य व्यञ्जनापेक्षया अनन्यत्वं पश्वपेक्षया अनन्यत्वं पश्वपेक्षया अनन्यत्वं तावत् प्रतीतिविषयत्वमादाय अनन्यत्वम् अन्यत्वं तावत् प्रतीतिविषय केवलं प्रतीतिविषयत्वम् आदाय एव वास्तविकस्थितिः न निश्चीयते तद्वद अत्र इति चेत् अवगतं वा एवं रीत्या भवतु ह्यः किञ्चित् अस्पष्टता आसीत् एवञ्च व्याप्तितः अनन्यः सन् कर्ता कर्मानुसारतः समवेतया आज्ञया च पुंसां संसृतिं करोति संसृतिग्रहणम् उपलक्षणं मुक्तेः अपि एवञ्च भुक्तिं मुक्तिं च करोति इति फलितोऽर्थः सहकारिकारणं कर्म हि द्विविधं कर्म किम् इत्युक्ते सहकारिकारणम् इत्युक्तम् इदानीम् अन्यदपि स्वीकर्तव्यं लोके कर्म कथम् अस्ति इत्युक्ते कर्म नाम क्रिया क्रिया कदा ज्ञानविषयः भवति इति पृष्टे क्रिया नाम इयम् अत्यन्तम् अपरिदृष्टा पूर्वापरीभूत अवयवा न हि पिण्डीभूता निदर्शयितुं शक्या इति उक्तं तथापि तत्र किं वाक्यपदीये किम् उक्तं क्रियायाः यानि साधनानि सन्ति तानि साधनानि अवलम्ब्य क्रियां तावत् वयम् अनुमिनुमः इत्युक्ते हस्तः यदा चलति तर्हि हस्तद्वारा चलनक्रियां तावत् तथा किञ्चित् आगतं किल वाक्यपदीये किं तत् अनुमानाद्वा किं भूषणसारे क्रिया नाम इयं तत्र कारिका किमस्ति दर्शनादनुमानाद्वा गुणभूतैरवयवैः समूहक्रमजन्मनां बुद्ध्या प्रकल्पिता भेदः क्रियेति व्यपदिश्यते दर्शनादनुमानाद्वा इति किञ्चिदागच्छति किल स्मृतवान् वा दर्शनादनुमानाद्वा इति भवतु या साधनानामेव अत्र पारोक्ष्यं क्रिया नाम सदा तत्र परोक्षभूता एव क्रिया तर्हि क्रियायाः पारोक्ष्यं परोक्षे लिट् इति एतत् सर्वं कथम् आगच्छति इति प्रश्नः एवञ्च साधनानामेव अत्र प्रत्यक्षत्वं परोक्षत्वम् एतद् अभिमतम् इति इदानीं श्रुतं वा इत्युक्ते तत्र व्यापारः तावत् परोक्षव्यापारः इत्युक्ते सदा यः परोक्षः तस्य परोक्षत्वं किमर्थं व्यावर्तकत्वम् अथवा परोक्षं व्यावर्तकं कथं भवति इति प्रश्ने तत्र साधनानामेव पारोक्ष्यम् अथवा प्रत्यक्षत्वम् अत्र अभिमतम् इति आगच्छति तद्वत् इदानीम् अत्र सहकारिकारणम् इति वदामः किल एतत् कर्म किं रूपं स्यात् इत्युक्ते साधनमपि न इदानीं साधनानां पारोक्ष्यम् इति उक्तं तदपि त्यजतु
इदानीं किञ्चित् कर्म अस्माभिः क्रियते, तत् कर्म क्रियते इति साधनानि आश्रित्य कर्म क्रियमाणं विद्यते इति वयम् अवगच्छामः। साधनं तावत् नष्टं अथवा साधनं विद्यते, साधनद्वारा क्रियां नैव अवगच्छामः, तदानीं तत् परोक्षक्रिया इति उच्यते। एतत् सर्वमपि न, एतादृशं सर्वम् अत्र न अभिमतं। क्रिया केनचित् क्रियते, तस्याः सूक्ष्मावस्था काचन कर्म इति उच्यते। जन्मान्तरीयं कर्म इत्युक्ते जन्मान्तरीयं कर्म अस्माकं तावत् संस्काररूपेण भवेत्। यत् संस्काररूपेण यत् विद्यते तदेव इदानीं किमिति निर्दिष्टं, कर्म इति निर्दिष्टम्। अवगतं वा? यतः जन्मान्तरकृतकर्माणि तदानीमेव समाप्तानि सन्ति, समाप्तानि खलु। तर्हि इदानीं तानि कर्माणि आश्रित्य कथं वा किञ्चित् करोति इत्युक्ते, सर्वेषामपि कर्मणां सूक्ष्म यथा वा यागादिषु अदृष्टं किञ्चित् अपूर्वं किञ्चित् अङ्गीक्रियते, तद्वत् सर्वेषामपि कर्मणाम् अदृष्टावस्था काचन अङ्गीकर्तव्या। सा एव तदेव अदृष्टं कर्म किं भवति? सहकारिकारणं भवति। सहकारिकर्म च द्विविधं, तच्च कर्म धर्माधर्मभेदेन। तर्हि इदानीं यदा जन्मान्तरे अस्माभिः धर्मकर्म कृतं, धर्मकर्म किं रूपं? क्रियारूपमेव। तादृशधर्म प्रत्यक्षधर्मकर्मणः क्रियायाः सकाशात् अदृष्टं किञ्चित् कर्म, तदेव कर्म धर्मकर्म। तत्तावत् कुत्र विद्यते? मीमांसकः किं वदन्ति? आत्मनि एव संस्काररूपेण भवेत्। अत्र अस्माभिः किं क्रियते इत्युक्ते, साधुकर्मविषये गुह्यादिगुह्यगोप्तात्मं गृहाणास्मत्कृतं जपं सिद्धिर्भवतु मे देव त्वत्प्रसादात् त्वयि स्थिते इत्युक्ते, एवम् अस्माभिः जपः इति यत् कर्म कृतं, जपः इत्युक्ते उपांशु जपः, मानसिकजपः, वाचिकजपः इति कश्चन, तस्य च कर्मणः सूक्ष्मावस्था ईश्वरे अवस्थायां स्थितं कर्म ईश्वरे समर्पितं। यत्किञ्चित् कर्म हे देव सदा सुकृतदुष्कृतं, सुकृतं कर्म नाम धर्मजनकं, दुष्कृतं कर्म नाम अधर्मजनकम्। एतदुभयं सूक्ष्मम् ईश्वरसमीपे वयं त्यजामः, न तु अस्माकम् आत्मनि संस्काररूपेण अस्ति इति न अस्माकं सिद्धान्तः। एतदुभयम् ईश्वरहस्ते समर्पितं। यत्किञ्चित् कर्म हे देव सदा सुकृतदुष्कृतं तन्मे शिवपदस्थस्य भुङ्क्ष्व क्षपय शङ्कर। सुकृतं भुङ्क्ष्व, दुष्कृतं क्षपय, यथाक्रमम् अन्वयः। तन्मे शिवपदस्थस्य मे तत् भुङ्क्ष्व क्षपय इत्युक्ते, सुकृतं कर्म भोक्तुम् अनुग्रहं कुरु, दुष्कृतं कर्म क्षपयितुम् अनुग्रहं कुरु। परन्तु एतदुभयम् आत्मनि न, ईश्वरे एव अस्ति। ईश्वरः एव सर्वं परिपालयति अस्माकम्। एवञ्च ईश्वरः जानाति, तादृशकर्मानुरोधेन अस्माकं सृष्टिं करोति। कर्म हि द्विविधं धर्माधर्मभेदेन। तत्र सिद्धान्ते धर्मः कः इत्युक्ते, तत्र यागः अनुष्ठीयते किल, सः वेदबोधितः विद्यते, तस्यापि कर्म इति नाम। तस्मात् यागात् यद् अपूर्वं जातं तदपि धर्म, तदपि किं धर्मः इति। अवगतं वा? अत्रापि एवमेव तत्र अदृष्टम् अपूर्वं सूक्ष्मं भवति, एतत् तावत् स्थूलं भवति। स्थूलं नाम किम् इत्युक्ते, साधनैः प्रतीयमानत्वं, साधनद्वारा प्रतीयमानत्वमेव तत्र स्थूलत्वम् इति। साधनद्वारा न प्रतीयमानत्वं परन्तु तदस्ति इति तद्भिन्नावस्था सूक्ष्मावस्था। सूक्ष्मा इति मीमांसकाः अङ्गीकुर्वन्ति वा इति न जाने, अहं वदामि। द्विविधं धर्माधर्मभेदेन, पुनरपि कायिकवाचिकमानसभेदेन।
एवञ्च धर्मकर्म कायिकं धर्मकर्म वाचिकं धर्मकर्म मानसिकं धर्मकर्म अधर्मकर्म अपि कायिकं धर्मकर्म मानसिकम् इत्येवं षोडा भवति पुनरपि कर्म त्रिविधम् इदानीं सूक्ष्मावस्था यतः सहकारिकारणम् इति वद ननु सूक्ष्मकर्म विद्यते किल स्थूलं कर्म विना सूक्ष्मं न सम्भवति परन्तु स्थूलं कर्म तदा तदा परिसमाप्तं भवति अस्मिन्नपि जन्मनि ह्यः मया होमः अनुष्ठितः इत्युक्ते होमः नाम किं रूपः आक्षन् रूपः कर्मरूपः सः गतः नष्टः तावदेव सः इदानीम् अद्य कथं वा भवितुमर्हति इति पृष्टे अवगतं वा अतः सूक्ष्मावस्था इति न वदन्ति संस्काररूपेण अदृष्टरूपेण अपूर्वरूपेण आत्मनि भवति इति वर्णयन्ति एतत् पुनः सञ्चितं प्रारब्धम् आगामि च इति पुनरपि कर्म इत्युक्ते सञ्चितं विद्यते किल सञ्चित अथवा एवं भवतु धर्मः विद्यते धर्मणः भेदत्रयं वाचिकं मानसिकं कायिकम् इति तत्र वाचिककर्म विद्यते किल तत्र प्रारब्धं सञ्चितम् आगामि मानसिकधर्मकर्म विद्यते किल तत्र प्रारब्धं सञ्चितम् आगामि तद्वत् मानसिकं धर्मकर्म विद्यते तत्र प्रारब्धं सञ्चितम् आगामि अधर्मकर्म विद्यते किल तत्रापि कायिकं वाचिकं मानसिकं तत्रापि कायिके सञ्चितम् आगामि प्रारब्धम् इत्येवं यदि पश्यामः तत्र नव अत्र नव मिलित्वा 16 विधकर्माणि भवेयुः एतेषाम् अन्येन प्रकारेण प्रारब्धम् इत्युक्ते तत्र एतेषां सर्वेषाम् अन्तर्भावः प्रारब्धकर्म तत्र धर्मः अधर्मः तत्र कति धर्मकर्मणि तावत् 3 भेदाः अधर्मकर्मणि 3 भेदाः मिलित्वा 6 पुनः तत् सञ्चितं विद्यते तत्र 6 आगच्छेयुः तदनन्तरम् आगामि तत्र 6 आगच्छति तर्हि मिलित्वा 18 एवञ्च 18 भेदाः अवश्यं भवेयुः तत्र प्रतिपादनप्रकारः विद्यते तावदेव तत्र कर्म सञ्चितं प्रारब्धम् आगामि चेति पूर्वजन्मसु अनेकेषु आर्जितं सञ्चितं बहुषु जन्मसु बहूनि कर्माणि क्षणमपि न तिष्ठति इति एकः आभानकं विद्यते किल तत्र कर्म विना कोऽपि चेतनः नैव तिष्ठति एकं क्षणमपि किमपि कर्म कुर्वन्नेव स्यात् तर्हि तत् कर्म अनेकजन्मसु तत् किम् उदाहरणार्थम् अस्माकं सेल् फोन् विद्यते सेल् फोन् मध्ये यद्यपि क्रियते तत्सर्वं तत्र किं सञ्चितं भवति किल एकं मेसेज् आगच्छति भवति एकं फ़ोन् कुर्मः तत्तावत् काल् मध्ये लाग् भवति एकं फ़ोन् आगच्छति लाग् भवति यदि फैल् ओपन् कुर्मः तदपि सर्वम् अस्मिन् एतन्मध्ये एकैकः अपि स्पन्दः अत्र संस्कृतः रेकार्ड् भूतः अस्ति तद्वत् अस्माकं जन्मनि इदानीं हस्तचलनं करोमि एतदपि एकं कर्म एव तादृशकर्मणा यदि धर्मः जातः धर्मरूपः यदि तत्कर्म विद्यते तर्हि सूक्ष्मत्वेन धर्मत्वेन सह स्यात् यदि अनेन कश्चन अधर्मः जातः अथवा अयमेव यदि अधर्मरूपः विद्यते तर्हि अधर्मकर्म भवेत् अवगतं वा एवञ्च अनेकजन्मसु अस्माभिः यद्यत् कृतं तस्य सर्वस्य किं नाम सञ्चितम् इति नाम पूर्वजन्मसु अनेकेषु आर्जितं सञ्चितं तेषां बहूनां कर्मणां मध्ये कर्मणः पक्वावस्था इति काचन अवस्था कर्मणामपि काचन का नाम पक्वावस्था इत्युक्ते फलं दातुं कानिचन कर्माणि यानि कर्माणि सिद्धानि सन्ति एवञ्च तादृशकर्मनिष्ठ फलदानोन्मुखता एव तद्गतपरिपक्वता कर्मसु किं परिपक्वता फले परिपक्वता भवति कर्मसु किं परिपक्वता इत्युक्ते
इदानीं प्रथमजन्मनि मया किञ्चित् कृतं, द्वितीयजन्मनि अन्यत् कृतं, परन्तु प्रथमजन्मनि यत् कृतं तत्तावत् कदाचित् परिपक्वं न स्यात्, द्वितीयजन्मनि यत् कृतं तत्तावत् परिपक्वं स्यात्। किं नाम परिपक्वं? फलं दातुम् उन्मुखं भवति। एवञ्च द्वितीयजन्मनि यत् कर्म कृतं परिपक्वं विद्यते, तदनुरोधेन अस्मिन् जन्मनि मम शरीरादिकं प्रयच्छति। तर्हि द्वितीयजन्मनि यत् कर्म कृतं यच्च परिपक्वं, तत् कर्म आधारीकृत्य एव ईश्वरः मम शरीरादिकं सृष्टवान् इति कारणात् तस्य कर्मणः प्रारब्धम् इत्युक्ते फलं दातुम् आरब्धम् इति प्रारब्धम् इति नाम। अवगतं वा? तन्मध्ये इत्युक्ते पूर्वजन्मसु अनेकेषु आर्जित सञ्चितकर्म मध्ये परिपक्वं देहादि आरम्भकं, देहः प्राणं मनः सर्वं भवतु, भोगः इत्येतत् सर्व आरम्भकं, एतत् सर्वम् आरब्धुं यत् कारणं विद्यते तत् देह आरम्भकम् इति उच्यते। देहारम्भकं कर्म तत् प्रारब्धं। तदपि प्रारब्धं त्रिविधम्: इच्छा प्रारब्धम्, अनिच्छा प्रारब्धं, परेच्छा प्रारब्धं चेति। प्रारब्धं विद्यते, प्रारब्धं तत्र देहाद्यारम्भकं विद्यते, तत्र इच्छा प्रारब्धम्, अनिच्छा प्रारब्धं, परेच्छा प्रारब्धम् इति। अवगतं वा? तत्र इच्छाम् आधारीकृत्य किञ्चित् कर्म ईश्वर इच्छां वा, तत्र अनेकानि परिपक्वानि फलानि सन्ति, सर्वाणि अथवा दशफलानि परिपक्वानि सन्ति। दशसु फलेषु अयं स्वयमेव एकं स्वीकरोति, तर्हि तस्य इच्छा प्रारब्धम् इति नाम। दशफलानि अपि परिपक्वानि किमपि भवतु इति अनिच्छया किञ्चित् फलं स्वीकरोति, तत् अनिच्छा प्रारब्धम्। तत्र आपणिकः वदति ननु एतत् स्वीकरोतु, एवञ्च अन्येच्छा। एवम् एव अस्य स्वरूपं वस्तुतः न विवृतं, ग्रन्थे न विवृतं, तथापि एतदेव इच्छा प्रारब्धम्, अनिच्छा प्रारब्धं, परेच्छा प्रारब्धं च इति। पुनरपि प्रारब्धं त्रिविधं: जनकं, धारकं, भोग्यं च इति। तत्र जनकप्रारब्धं, धारकप्रारब्धं, भोग्यं प्रारब्धं। जनकप्रारब्धम् इत्युक्ते इदानीं शरीरादिकं पश्यतु, इदानीं यथा वा सेल् मध्ये एकैकमपि तत्र सर्वोपि व्यापारः तत्र पञ्जीकृतः भवति। तद्वत् शरीरे अस्मिन् जन्मनि अस्माकं शरीरादीनां सृष्टिः भवति, तदर्थमपि एकं प्रारब्धम् अपेक्ष्यते। तदनन्तरं तावत् इतः परं शरीरजनन अनन्तरं भोग्यवस्तूनि सन्ति, तेषु मम एतादृशशरीरस्य प्रवृत्तिः भवति। यद्यपि इड्ली अस्ति तथापि इड्ली खादितुं न शक्नोति अयम्, अस्य स्थालिकायां तावत् दोसै पतितं। किं कारणम् इत्युक्ते दोसै एव खादनीयम् इति तादृशं किञ्चित् प्रारब्धं विद्यते, तच्च भोग्यं प्रारब्धम् इति। तदनन्तरं धारकं, लैफ् लीड् कर्तुं यत् प्रारब्धं विद्यते, एवमेव त्वया जीवनस्य चालनं कर्तव्यम् इति विद्यते किल, तदर्थं किञ्चित् तदेव धारकम् इति। पुनरपि प्रारब्धं त्रिविधं: जनकं, धारकं, भोग्यं। प्रारब्धभोगकाले कर्तारं शिवं विना स्वकर्तृताभिमानेन अनुष्ठितम् आगामि कर्म। आगामि कर्म इत्युक्ते शैवसिद्धान्तः किं विधत्ते इत्युक्ते दीक्षां गृहीत्वा यद्यत् कर्म करोति स्म, तत्र सर्वेपि बहवः सर्वेपि महान्तः एवमेव वदन्ति, यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम्
मया किमपि तत्र भोजनं क्रियते तदपि ईश्वरेच्छा ईश्वरचिन्तनां विना यदि क्रियते तर्हि इदानीं ननु इदानीं तावत् अहम् एकं ताडयामि ईश्वरचिन्तां विना यदि ताडयामि तर्हि अनेन ताडनेन अधर्मरूपम् एकं कर्म तावत् भाविकाले मम आगमिष्यति तस्य किं नाम आगामि ईश्वरं स्मृत्वा ताडयामि इत्युक्ते वस्तुतः अस्य ताडनार्थं मम इच्छा नास्ति तथापि अहम् अध्यापकपदव्याम् अस्मि अस्य छात्रस्य शिक्षणाय मया ताडनं कर्तव्यं मम इच्छया न ताडयामि तत्र मम कर्म विहितं कर्म इति कृत्वा ताडयामि इति ईश्वरं स्मृत्वा ईश्वरः एव ईश्वरं स्मृत्वा यदि ताडयामि तर्हि तेन ताडनेन आगामिकाले किञ्चित् कर्म न उत्पद्येत ईश्वरस्मृतिं विना यदि करोमि तर्हि तत् किं भवति आगामिकर्म भवति ईश्वरकर्मपूर्वकं यदि करोमि तर्हि स्मरणपूर्वकं यदि करोमि तर्हि आगामिकर्म न भवति एवं च तद्वदति प्रारब्धभोगकाले प्रारब्धस्य भोगकाले अत एव मया कदाचित् उक्तम् एवम् अप्पय्यदीक्षितः वदति किं दीक्षितः किमपि करोति परन्तु किमपि इत्युक्ते विहितमेव कर्म कुर्यात् विहितस्य कर्म कुर्यात् अविहितस्य तावत् अविहितं कर्म न कुर्यात् विहितकर्मकरणकाले अपि मम इच्छया करोमि मम स्पृहया करोमि मम कोपेन करोमि इति तद्विना ईश्वरः सर्वम् ईश्वरार्पणम् ईश्वरार्थमेव अहं करोमि न महाशिवाय महा इति तावत् जीवस्य मौ महा इति इति जीववाचकः शब्दः महा इत्युक्ते पशोः न शिवाय इत्युक्ते एतत् कर्म पशोः कृते न करोमि परन्तु ईश्वराय करोमि इति सर्वं तावत् ईश्वरार्पणम् इति वक्तव्ये नमः शिवाय इति वक्तव्यम् ईश्वरार्पणम् इति वक्तव्ये नमः शिवाय ईश्वरार्पणम् इत्यस्य यः अर्थः यत् तात्पर्यं तदेव नमः शिवाय इत्यस्य तत् किं वदति प्रारब्धभोगकाले कर्तारं शिवं विना स्वकर्तृताभिमानेन अहमेव करोमि इति तादृश अभिमानेन यदि अनुष्ठितं तर्हि तत् किं भवति आगामिकर्म भवति एवं त्रिविधं कर्म प्रकारान्तरेण पञ्चविधम् एतत् सर्वं विद्यते किल एतत् सर्वं प्रकारान्तरम् इत्युक्ते किम् अस्माभिः निवृत्तिकला प्रतिष्ठाकला विद्याकला शान्तिकला शान्त्यतीतकला इति पञ्चविधकलाः अस्माभिः अङ्गीकृताः पञ्चसु अपि कलासु एकैकस्याम् अपि कलायां बहूनि तत्त्वानि सन्ति तानि बहूनि इति न तानि निर्दिष्टानि तत्त्वानि सन्ति कलान्तर्गतेषु तत्तत्तत्त्वेषु तानि निर्दिष्टानि भुवनानि सन्ति अवगतं वा एतत् तृतीयं वर्णाः पदानि मन्त्राः तत् तृतीयं त्यजतु एकैकः अपि जीवः कश्चन जीवः निवृत्तिकलान्तर्गत तत्त्वविशेषान्तर्गत भुवनविशेषे यदि जनिं प्राप्नोति तर्हि तत्र कानिचन एव कर्माणि कर्तुं सः पारयति स एव प्रतिष्ठाकलान्तर्गत तत्त्वविशेषान्तर्गत भुवनविशेषे यदि जनिं प्राप्नोति तत्र कानिचन एव कर्माणि सः कर्तुं पारयति एवमेव विद्याकलान्तर्गत तत्त्वविशेषान्तर्गत भुवनविशेषे यदि जनिं प्राप्नोति तत्र कानिचन कर्माणि कर्तुं पारयति एवं शान्तिकलायाम् एवं शान्त्यतीतकलायां तत्र पञ्चसु अपि कलासु कर्माणि भिन्नभिन्नानि सन्ति निवृत्तिकलायां यानि कर्माणि तानि लौकिककर्माणि प्रतिष्ठाकलायां यानि कर्माणि तानि वैदिककर्माणि विद्याकलायां यानि कर्माणि तानि आध्यात्मिककर्माणि शान्तिकलायां यानि कर्माणि तानि अतिमार्गिककर्माणि
शान्तितीतकलायां यानि कर्माणि तानि मान्त्रिककर्माणि अथवा मन्त्रतन्त्राणि किं तत् इत्युक्ते तद्वदति तत्र स्मृत्यादिषु पुराणादिषु इतिहासादिषु अन्यत्र सर्वत्र विहितानि कर्माणि यानि सन्ति तानि लौकिकानि अथवा अस्माभिः इंजिनियरिंग इत्येतत् सर्वं पठ्यते एतत् सर्वं लौकिकं सम्यक् संगीतं गायति संगीतज्ञानम् अतीव अद्भुतं विद्यते तथापि तत् लौकिकमेव चित्रणज्ञानं चित्रणकौशलम् अतीव विद्यते तथापि तद् लौकिकं प्रोग्रामिंग मध्ये अत्यन्तं निष्णातः लौकिकमेव एतत् सर्वं लौकिकं वैदिकं नाम किं वेदेषु विहितानि यागादीनि सन्ति किल तानि वैदिकानि तदनन्तरम् आध्यात्मिकानि तत्र उपनिषत्सु काश्चन उपासनाः दहरोपासना प्रणवोपासना इत्येवं काश्चन उपासनाः प्रतिपादिताः तासाम् आध्यात्मिककर्माणि इति नाम योगशास्त्रेषु यमनियमासन प्राणायाम प्रत्याहार धारणा ध्यान समाधयः एतानि कर्माणि अतिमार्गिककर्माणि शैवागमेषु आगमेषु विहितानि कर्माणि मान्त्रिकानि अत्र मान्त्रिकशब्दः परन्तु कामिकागमे यदि चिन्तय मन्त्रतन्त्र इति शब्दः विद्यते मन्त्रशब्दः तन्त्रशब्दः इति मन्त्रतन्त्र एवञ्च मन्त्रतन्त्रशब्देन आगमेषु विहितानि कर्माणि एवं रीत्या यदि पश्यामः तर्हि कर्माणि पञ्चविधानि एवं त्रिविधं कर्म प्रकारान्तरेण पञ्चविधं लौकिक वैदिक आध्यात्मिक आतिमार्गिक मान्त्रिक भेदेन पञ्चधा तत्र लौकिकं निवृत्तिकलास्थितभुवन अन्यत् तत्र मया तावत् किम् उक्तं निवृत्तिकलान्तर्गत तत्त्वविशेषान्तर्गत भुवनविशेषे जनिं प्राप्तवतः यानि कर्माणि तानि लौकिकानि इत्युक्तं किल तत्र कश्चन परिष्कारः येषां कर्मणाम् अनुष्ठानेन कर्मानुष्ठानफलं भोगः विद्यते किल सः भोगः निवृत्तिकलायाम् एव भवति तानि कर्माणि लौकिकानि इत्युक्ते इदानीं तावत् कानि लौकिकानि इत्युक्ते इदानीं वयं सर्वं लोक उपकारं कुर्मः तदेव शिवधर्मः पशुधर्मः इति एवं रीत्या विभागः कृतः विद्यते अस्माकं ग्रन्थेषु पशुधर्मान् बहून् करोति सः परन्तु तेषां फलं किम् इत्युक्ते निवृत्तिकलायां यानि भुवनानि सन्ति तत्र एव भोगः भवति तादृशकर्माणि लौकिकानि अवगतं वा निवृत्तिकलास्थितभुवनभोगप्रापकं स्मार्तकर्मजन्यं तत्सर्वं स्मार्तकर्म किं तत् इष्टापूर्तं किं तत्र अन्नशालाः करोति तडागप्रतिष्ठां करोति तत्र लौकिकानां कृते यद्यद् उपयोगी भवति तत्सर्वं करोति कुत्र स्मृत्यादिषु इत्युक्ते स्मृतौ पुराणादिषु वा यद्यदुक्तं तत्सर्वं करोति सम्यक् करोति किं भवति निवृत्तिकलास्थितभुवनेषु एव एतत् फलभोगः भवति इष्टापूर्तादिस्मार्तकर्मजन्यं प्रतिष्ठाकलाव्याप्तभुवनभोगप्रापकं किम् इत्युक्ते वेदविहितयागादिजन्यं वैदिकम् एवञ्च वेदविहितानां कर्मणां करणेन यः भोगः सः निवृत्तिकलापर्यन्तमेव प्रतिष्ठाकलास्थितभुवनेषु एव सः भोगः तदतिक्रम्य भोगः न भवति वैदिकं विद्याकलाव्याप्तभुवनभोगप्रापकं वेदोदित उपासनाजन्यम् इत्युक्ते उपनिषत् आध्यात्मिकम् उपासना एवञ्च
वेदोदितयागमार्गः अन्यः वेदोदित उपासनामार्गः यागमार्गः इत्युक्ते शुद्धकर्मरूपः एव स्यात्। उपासना इत्युक्ते तदतिरिच्य मानसिकव्यापाराः अपि बहवः भवेयुः। शान्तिकलाव्याप्तभुवनभोगप्रापकं योगाभ्यासजनितम् आतिमार्गिकम् अतिमार्गः इति तस्य नाम। अतिमार्गजन्यम् आतिमार्गिकम्। शान्त्यतीतकलाव्याप्तभुवनभोगप्रापकं ज्ञानाभ्यासविशेषजन्यं मान्त्रिकं ज्ञानाभ्यासः। तदपि ज्ञानाभ्यासः इति उक्तं। शैवागमोक्तज्ञानाभ्यासविशेषजन्यं मान्त्रिकम् इति बोध्यम्। अत्र एवं यद्यपि वर्णयन्ति तथापि शैवागमविहितदीक्षादिना इति तद्वदेयुः। दीक्षादिना यत् फलं भवति तत् ज्ञानाभ्यास। तत्र ज्ञानाभ्यास इति सामान्यशब्दः ज्ञानाभ्यासरूपशब्दः, परन्तु शैवागमोदित कर्मकरणम् इति तत् अन्यत्र वयं पश्यामः। अत्र तावत् एवमेव भवति। शान्त्यतीतकलाव्याप्तभुवन एवञ्च ज्ञानाभ्यासविशेषेण, ज्ञानाभ्यासः अपि न ज्ञानाभ्यासविशेषेण किन्तु शैवागमोक्तज्ञानाभ्यासः स एव ज्ञानाभ्यासविशेषः। तेन किं फलं जन्यं भवति इत्युक्ते शान्त्यतीतकलास्थितभुवनेषु भोगः भवति, मान्त्रिकम् इति बोध्यम्। आज्ञारूपा चिच्छक्तिश्च वस्तुतः एका एव कार्यभेदात्। ईश्वरस्य चिच्छक्तिः किं रूपा भवति? आज्ञारूपा भवति। आज्ञा एव ईश्वरः आज्ञां करोति इति वदामः किल। ईश्वरस्य आज्ञा एव शक्तिः। அம்பாள் சுவாமி அம்பாள் துவாரா அனுகிரகம் பண்ணாங்க. அனுகிரகமே அம்பாள் தாண்டா. அது சப்தத்தினால சொல்ல முடியாது. ஈஸ்வரனுடைய ஒரு வியாபாரமும் என்ன பேர்? அம்பாள் தான், சக்தி தான். அப்படி சொல்லணும். அது கொஞ்சம் கஷ்டம். அது சுவாமி அனுகிரகம் பண்ணாருன்னு அனுகிரகமே சக்தி தாண்டா. சப்தம் கிடையாது. அந்த விவரணம் பண்ணுறதுக்கு நமக்கு லௌகிக சப்தம் கிடையாது. ஆஜ்ஞாரூபா சிச்சக்திஷ்ட வஸ்துதः ஏகைவ कार्यभेदात् प्रथमं पंचधा भवति। आदिशक्तिः, पराशक्तिः, इच्छाशक्तिः, ज्ञानशक्तिः, क्रियाशक्तिश्च पंचधा कार्यभेदात्। एवञ्च आदौ शक्तिः आदिशक्तिः, तदनन्तरं पराशक्तिः, इच्छाशक्तिः, ज्ञानशक्तिः, क्रियाशक्तिः. இப்படிதான் அஞ்சு பேதங்கள். அதுக்கப்புறம் தான் மாரி காளி இதெல்லாம் அதுக்கப்புறம் அதனுடைய ஈஸ்வர प्रवृत्तौ संबंधी भेदात् शक्ति नाम भिद्यते, शक्तेः नाम भिद्यते। तथा वामाज्येष्ठादिभेदेनापि व्यवह्रियते। ईश्वर चिच्छक्तिरेव वामाज्येष्ठा। सर्वस्याः अपि एकमेकं कार्यं विद्यते। वामा वमति उद्गिरति इति वामा इत्युक्ते यया शक्त्या ईश्वरः स्वनिष्ठ आज्ञारूप चिच्छक्तिः यदा उपादानकारणे तत्र निलीनानि कार्याणि बहिः आनयति, तादृशशक्तेः वामा इति नाम। वमति अन्तः स्थितानि वस्तूनि बहिरानयति, तदर्थं व्यापारविशेषः। बहिः विद्यमानस्य अन्तः निक्षेपनार्थं व्यापारविशेषः। प्रसारः इति तदपि अत्रैव तादृश व्यापारस्य एवं शक्तेः एवं वामा ज्येष्ठा सर्वस्यापि एवमेव। ज्येष्ठा, रौद्री, काली, कलविकरणी, बलविकरणी, बलप्रमथिनी, सकुंकुतिनी, शक्तीनामपि न केवलं नाम नास्ति, पृथक् पृथक् व्यापाराः। तादृशव्यापार अनुरोधेन वामा इति नाम, ज्येष्ठा इति नाम। तथा वामा ज्येष्ठादिभेदेनापि व्यवह्रियते। तथा परशिवे शक्तिः इति, वागीश्वरे वागीश्वरी इति, सदाशिवे मनोन्मनी इति, ईश्वरे महेश्वरी इति,
रुद्रे उमा इति विष्णौ श्रीः इति ब्रह्मणि सरस्वती इति च व्यवह्रियते एका एव परशिवसमवेत आज्ञारूपा चिच्छक्तिः चिच्छक्तिरेव परशिवविषये शक्तिः इति वागीश्वरविषये वागीश्वरे इत्युक्ते विषयसप्तमी स्वीकर्तव्या नागीश्वरविषये वागीश्वरी इति सदाशिवविषये मनोन्मनी इति ईश्वरविषये महेश्वरी इति रुद्रविषये उमा इति विष्णुविषये श्रीः इति ब्रह्मविषये व्यवह्रियते प्रतिपदार्थः हि दयावस्थः भोगावस्थः अधिकारावस्थः इति एक एव त्रिधा व्यवह्रियते। इदानीम् एतावत् शक्तिपदार्थः कर्मनिरूपितं तदनन्तरं तावत् सहकारिकारणम् इति आज्ञया समवेतया इत्युक्ते करणं विवृतं कः करोति कर्ता करोति पतिः एवं कर्तृविवरणं लयावस्थः लयः अवस्था यस्य सः लयावस्थः लयरूप अवस्था यस्य सः लयावस्थः वयं लयावस्था स्थितः इति वदामः स्पष्टार्थं भोगावस्था तथा परनाद परबिंदु परबिंद्वपरनादापरबिंदु सदाशिवेश्वर रुद्रविष्णु ब्रह्मरूपेण नवभेद व्यवह्रियते। इदानीं लयः भोगः अधिकारः केचन किम् अन्यथा चिन्तयन्ति अधिकारं करोति इति अधिकारशिवः एव उपरि अतः लयशिवः अधिकारशिवः भोगशिवः भोगशिवः इत्युक्ते तस्य भोगः भवति तथा नास्ति क्रमः लयशिवः भोगशिवः अधिकारशिवः ममापि आरम्भे एवं भ्रान्तिः आसीत् अधिकारः इत्युक्ते यः उपरि विद्यते स एव किल अधिकारी इति उच्यते परन्तु अत्र अधिकारमलम् इति उच्यते अत्र एतैः वस्तुभिः साकं यदा सम्बन्धः तदानीं तावत् कमिट्मेण्ट् भवति कमिट्मेण्ट् एव अत्र अधिकारशब्देन उच्यते। इदानीम् अधिकारशिवस्य एव महेश्वरस्य एव अधिकं कमिट्मेण्ट् विद्यते केन प्रपञ्चेन साकम् अतः स एव अधिकारशिवः तदनन्तरं सः भोगार्थम् उद्युक्तः अतः भोगशिवः किमपि न करोति इति लयशिवः परन्तु तदनन्तरं तावत् तत्र एतेषां मिलित्वा नवभेदाः सन्ति तिरुमन्दिरे अपि नवन्तरुं भेदङ्गल् इति तिरुमन्दिरे अस्ति इत्युक्ते मध्ये सदाशिवः उपरि चत्वारः शिवाः अधः चत्वारः शिवाः उपरि इत्युक्ते कथम् इत्युक्ते परनादः परबिन्दुः अपरनादः अपरबिन्दुः इत्येवं तावत् तत्र चत्वारः मध्ये कः इत्युक्ते सदाशिवः तस्य अधः कः के इत्युक्ते ईश्वरः रुद्रः विष्णुः ब्रह्मा आहत्य नव परनाद परबिन्दु अपरनाद अपरबिन्दु सदाशिव ईश्वर रुद्र विष्णु ब्रह्मरूपेण नवभेदः व्यवह्रियते। चत्वारः आदितः भेदाः निष्कलाः निष्कलाः इत्युक्ते कलातः निष्क्रान्ताः इत्युक्ते तत्र कलया साकं कलोपलक्षित 31 तत्त्वैः साकं यस्य सम्बन्धः एव सुतरां नास्ति तस्य निष्कलः यद्यपि तत्र निष्क्रान्तः कलायाः निष्कलः इति तत्र व्युत्पत्तिः निष्क्रान्तः कलायाः इत्युक्ते एतावत्पर्यन्तं कलया साकं सम्बन्धः इदानीमेव बहिरागतः इत्यर्थः स्यात् परन्तु यद्यपि शब्दः तथा अस्ति तथापि निष्क्रान्तः इति अस्तु तत्र कलाया साकं सम्बन्धस्य अत्यन्ताभावः अत्यन्ताभावः एव किल सम्बन्धस्य अत्यन्ताभावः एव तदेव तद्ध्वंसाभावः इत्युक्ते किञ्चित् सम्बन्धः आसीत् रागभावः इत्युक्ते इतः परं सम्बन्धः भविष्यति इत्यर्थः तदनन्तरम् अन्योन्याभावः तदपि न इत्यतः अत्यन्ताभावः एव अतः निष्कलः इत्युक्ते कला सम्बन्धप्रतियोगिक अथवा कलाप्रतियोगिक अत्यन्ताभाववान् इत्यर्थः साधु वा कलाप्रतियोगिक
अत्यन्ताभाववान् कः इत्युक्ते उपरितन एते चत्वारः अतः एतेषां निष्कला इति सत्यं साधु वा सरिवरुण्डा न इदाच तदनन्तरं तावत् एकस्य पञ्चमस्तु निष्कलसकलः पञ्चमः कः सदाशिवः तस्य तावत् सकलनिष्कलत्वं तत् निष्कलसकलः इति शब्दः प्रयुज्यते अस्माकं तावत् अल्पाच्तरं पूर्णम् इति तावत् सकलनिष्कलः इत्येव वर्तते परन्तु निष्कलसकलः इत्युक्ते तदपि साधु एव अभ्यर्हितं पूर्वम् इति विद्यते यः निष्कलः सः अभ्यर्हितः इत्युक्ते पूज्यः कस्य अपेक्षया सकलापेक्षया एवञ्च अभ्यर्हितस्य पूर्वं निपातः इति कारणात् निष्कलसकलः इत्युक्ते अपि असाधुः नास्ति कः पञ्चमः अन्ये चत्वारः सकलाः इत्युक्ते महेश्वरस्य रुद्रस्य विष्णोः ब्रह्मणश्च कलया साकम् इत्युक्ते कलोपलक्षित 31 तत्त्वैः साकं सम्बन्धः अस्ति इत्येवम् अर्थः तदनन्तरं ननु एकस्मिन्नेव विरुद्धधर्मद्वयस्य सम्भवः न भवति किल तत् कथं वा पञ्चमे निष्कलत्वं सकलत्वम् इति यद्वयम् इति एकस्य सदाशिवस्य सकलनिष्कलद्वैरूप्यं कथम् इदानीं पश्यतु निष्कलसकल इति न उक्तं सकलनिष्कलद्वैरूप्यं कथम् इति चेत् सत्यम् इति वदति उद्योगकलासाहित्येन सकलत्वस्य अधिकारमनसराहित्येन निष्कलत्वस्य च विरोध असम्भवात् जनपुटकारे उद्योगकलासाहित्येन 93 उद्योगकलासाहित्येन सकलत्वस्य अधिकारमलराहित्येन 94 एकस्य सदाशिवस्य विरोधादिपरितवाक्यानि मात्रकालं न विद्यन्ते अधिकारमलराहित्येन निष्कलत्वस्य च विरोध असम्भवात् सः वदति वस्तुतः अत्र कला तत्र निष्कलः इति विवरण इति शब्दे कलाशब्देन कलातत्त्वमारभ्य सर्वं ग्राह्यम् इत्युक्ते कलाद्यारभ्य कलोपलक्षित तत्त्वैः साकं सम्बन्धः नास्ति किम् अधिकारमलराहित्येन अधिकारमलं विद्यते किल अधिकारमलं नास्ति इति कारणात् तस्य निष्कलत्वम् अधिकारमलं यदि अस्ति तर्हि सर्वं कर्म कुर्यात् सः अधिकारमलं नास्ति इति तन्मनसि अधिकारमल इति विद्यते अधिकारकला इत्युक्ते साधु इति अहं चिन्तयामि अधिकारमल अधिकारकला तदेव साधु इदानीं सः किं वदति अन्यथा वदामि एतावत्पर्यम् इत्युक्तं तत् विस्मरतु वदति तत्र ईश्वर रुद्र ब्रह्म विष्णु विषये सकलशब्दस्य अथवा तत्र जीवानां विषये सकलः प्रलयाकलः विज्ञानाकलः इति उक्तं किल तत्र सर्वत्र कलाशब्देन कलातत्त्वं ग्राह्यं सदाशिवविषये सकलः निष्कलः इति वदामः किल तत्र तादृशपदघटककलाशब्देन कलातत्त्वं न ग्राह्यम् अपि तु कश्चन अंशः ग्राह्यः कलातत्त्वं न कः अंशः सः सदाशिवः विद्यते किल सः तावत् उद्युक्तः विद्यते इदानीं लयशिवः भोगशिवः अधिकारशिवः लयशिवः नाम कः सर्वं कर्तुं शक्तिः विद्यते परन्तु किमपि न करोति सः शक्तः इति शक्ततावस्थायां तस्य लयशिवः परशिवः इति नाम स एव कस्मिंश्चित् काले लोकसृष्टिं कर्तुम् उद्यतते तदानीं तत्र कः अंशः विद्यते उद्योगः विद्यते तदेव उद्युक्तावस्था इति उच्यते
तदनन्तरं स एव शिवः न केवलम् उद्योगं कृतवान् परन्तु कर्म न कृतवान् इति न, कर्मादिकं कर्तुं प्रवर्तते, सः प्रवृत्तः, प्रवृत्तावस्थायां तस्य अधिकारशिवः इति नाम। केवलम् उद्योगावस्थायां भोगः इति, एवञ्च तत्र लयावस्था, भोगावस्था, अधिकारावस्था, लयः भोगः अधिकारः, तत्र शक्तः उद्युक्तः प्रवृत्तः। इदानीं यः उद्युक्तः, यः भोगावस्थः, तस्य विषये सकलनिष्कलः इति शब्दः प्रयुक्तः। तर्हि तस्य एव सकलत्वं निष्कलत्वम् इत्येतदुभयं कथं सम्भवति इति प्रश्नः। तदानीम् अयं वदति, तस्मिन् इत्युक्ते सदाशिवपरतया यदा सकलनिष्कलशब्दः प्रयुज्यते तदानीं कला इति शब्दः तावत् सकलः इत्यत्र कलया सहितः, कला नाम उद्योगकला, उद्योगरूपः कश्चन अंशः, उद्युक्तः एव किल, एवञ्च उद्योगकलया सहितत्वात् सः सकलः। यद्यपि उद्योगः तदापि अधिकारकलया साकं सः न सम्बद्धः, केवल अधिकारकलया साकं सम्बद्धः महेश्वरः एव। अतः अधिकारकलाराहित्यात् निष्कलः, उद्योगकला साहित्यात् सकलः। अत्र किम् उक्तम्, अधिकारकला राहित्येन इति उक्तं, तत् सः पाठः स्वीकृतः। अतः तावत् अधिकारकला साहित्येन अस्ति, तदेव साधु। उद्योगकला साहित्येन सकलत्वस्य, अधिकारमला राहित्येन निष्कलत्वस्य च विरोध असम्भवात्। तत्र परशिवः एकविधः, सदाशिवः पञ्चविधः, ईश्वरः पञ्चविंशतिविधः इति वातुले व्यक्तम् उक्तम्। इदानीं किम् उक्तम्, एतादृश नवविधभेदाः उक्ताः किल, तत् सर्वं त्यजतु। प्रथमं किम् उक्तं, परशिवः सदाशिवः ईश्वरः इति उक्तं किल। परशिवः लयावस्थः, सदाशिवः तावत् भोगावस्थः, महेश्वरः अधिकारावस्थः। वस्तुतः परबिन्दुः परनादः, अपरबिन्दुः अपरनादः इति चतुर्णां तावत् परशिवे अन्तर्भावः, परशिवकोटौ अन्तर्भावः। तदनन्तरं सदाशिवे कोऽपि भेदः न उक्तः। तदनन्तरं चत्वारः भेदाः सन्ति किल, तत्र ईश्वरः रुद्रः विष्णुः ब्रह्मा। तत्र रुद्रविष्णुब्रह्मणाम् ईश्वरेणान्तर्भावः, ईश्वरापेक्षया अधस्तना स्थितिः, तत्र एव तेषां सत्ता विद्यते। अतः तत्सर्वं त्यजतु। इदानीं प्रथमं लयः भोगः अधिकारः इत्युक्तं किल, तत्र लयः कः इत्युक्ते परशिवः। परशिवः एकः एव, सदाशिवः पञ्चविधः इत्युक्ते सदाशिवस्य तावत् सादाख्यम् इति नाम्ना कर्तृसादाख्यं, कर्मसादाख्यम्, ईश्वर स्मृतवान्, सादाख्यं पञ्चसादाख्यम् इति। अतः सदाशिवः पञ्चविधः, पञ्चसादाख्यानि आदाय सदाशिवः पञ्चविधः। ईश्वरः विद्यते किल, सः पञ्चविंशतिविधः, पञ्चविंशति ईश्वरमहेश्वरभेदाः इति सन्ति। इत्युक्ते सोमास्कन्दः, चन्द्रशेखरः, तदनन्तरं तावत् भिक्षाटनः, गजारिः, कालारिः, कामारिः, इत्येवं सन्ति किल। तेषां तावत् पञ्चमूर्तीनां सृष्टिमूर्तित्वं, पञ्चमूर्तीनां स्थितिमूर्तित्वं, कल्याणसुन्दरः, उमासहितः इत्येवं सन्ति किल। पञ्चमूर्तीनां संहारमूर्तित्वं, पञ्चानां तिरोधानमूर्तित्वं, पञ्चानाम् अनुग्रहमूर्तित्वम् आहत्य पञ्चविंशतिमूर्तयः एतेषां महेश्वरतत्त्वे अन्तर्भावः। कुत्र एतत्, वातुलागमे उक्तः, व्यक्तमुक्तम्। एवं प्रतिपदार्थः सूत्रद्वयेन प्रत्यपादि।
तत्र च ईश्वरसिद्धौ यद्यपि शैवमते चिच्छक्तिरेव आत्मशिवे मानं तथापि पररीत्या परः बोधनीयः इति अनुमानमपि अत्र कार्यलिङ्गकम् उपदेशलिङ्गकम् उपन्यस्तम्। शैवरीत्या शैवमते तावत् ईश्वरः विद्यते इत्यत्र किं प्रमाणं प्रकृते तावत् अनुमानप्रमाणं प्रदर्शितम्। वस्तुतः किं प्रमाणम् इत्युक्ते आत्मशिवे चिच्छक्तिरेव मानं। तत्र किम् उक्तं प्रमाणं किमुक्तं शैवपरिभाषां चिच्छक्तिरेव मानम् इत्युक्तत्वात् इदानीम् एतावत्पर्यन्तं सूत्रद्वयेन अनुमानं प्रमाणत्वेन स्वीकृत्य एव ईश्वरः साधितः। किमर्थं यदि चिच्छक्तिरेव अनुमानं चिच्छक्तिरेव प्रमाणं प्रमाणे अनुमानस्य तदेव किल चिच्छक्तिरेव यदि प्रमाणं तर्हि अनुमानस्य चिच्छक्तिरूपप्रमाणापेक्षया भिन्नत्वात् अथवा अनुमानस्य प्रमाणत्वाभावात् शैवरीत्या प्रमाणत्वाभावात् कथं वा अनुमानप्रमाणेन ईश्वरः साधितः इत्युक्ते सत्यम् ईश्वरसिद्धौ यद्यपि शैवमते चिच्छक्तिरेव आत्मशिवे मानं तथापि पररीत्या परः बोधनीयः। पररीत्या सर्वेपि कुत्र सर्वेषामपि अनुमानम् इति एकं प्रमाणत्वेन अङ्गीकृतं विद्यते सर्वैः। बोधनीयः इति अनुमानमपि अत्र कार्यलिङ्गकम् अनुमानम् उपदेशलिङ्गकम् अनुमानम् उपन्यस्तं। तत् किं कार्यलिङ्गकम् उपदेशलिङ्गकम्। कार्यलिङ्गकं नाम तत्र जगति कार्यत्वं प्रथमम् अनुमीयते। यतः कार्यत्वम् अतः सकर्तृकत्वम्। उपदेशलिङ्गम् इत्युक्ते स च कर्ता किं रूपः इत्युक्ते शिवरूपः इति तथा उपदेशः। एवञ्च कार्यलिङ्गकम् अनुमानम् उपदेशलिङ्गकम् अनुमानम्। उपदेशलिङ्ग अनुमानं किं कुत्रापि दृष्टं वा त्वया? इतोपि तत्र विवृत्या साकम् अनन्तरं पश्यामः। तदेव सः एव वदति तत्र कार्यलिङ्गक अनुमानम् एवं विप्रतिपन्नं जगत् कर्तृजन्यं कार्यत्वात् घटवत्। अवगतं वा? तदेव पूर्वं तत्र विप्रतिपन्नं जगत् विप्रतिपन्नम् इत्युक्ते द्रविडभाषायां विवादपोरुळ् उक्तं किल मया? विवादत्तुक्कु डिस्प्यूट् इति वदन्ति। विवादत्तुक्कु उर्यवन् चर्चैक्कु उर्यवन् तस्य विमतं विप्रतिपन्नं। विप्रतिपन्नम् इत्युक्ते विरुद्धप्रतिपत्तिविषयत्वं। विप्रतिविषयकं न विरुद्धप्रतिपत्तिविषयः एव। विषयकम् एवञ्च विप्रतिपन्नं जगत् इत्युक्ते विरुद्धप्रतिपत्तिविषयः इत्यर्थः। जगत् विप्रतिपन्नं जगत् कर्तृजन्यं किं कार्यत्वात् इति वदति। तर्हि तत्र यदि अनुमानद्वयं स्वीकुर्मः तर्हि सावयवत्वात् कार्यत्वं कार्यत्वात् सकर्तृकत्वं कार्यत्वात् सकर्तृकत्वम् इति तदेव अत्र घटवत्। अत्र सिद्ध्यन् कर्ता लाघव इदमेव तावत् उपदेश सिद्ध्यन् कर्ता इत्युक्ते कर्ता तावत् सिद्धः। तर्हि बहवः कर्तारः भवन्तु इति पृष्टे लाघवाद् एक एव सिद्ध्यति इति न अस्मदादिना अर्थान्तरम् इत्युक्ते लाघवः किमर्थं कर्तृसिद्धिः भवतु अथवा जगतः सकर्तृकत्वं भवतु परन्तु एककर्तृकत्वं मास्तु अनेककर्तृकत्वम् अस्तु इत्युक्ते लाघवात् सर्वैरपि एक एव कर्तृत्वेन अङ्गीकर्तव्यः इति एककर्तृनिष्ठ एकत्वाङ्गीकारे तावत् कस्यापि विप्रतिपत्तिः न भवति। अत्र सिद्ध्यन् कर्ता लाघवाद् एक एव सिद्ध्यति इति न अस्मदादिना अर्थान्तरम्। सिद्ध्यतो धर्मस्य नित्यत्वे एकत्वे च लाघवम् इति किम् अस्ति? सिद्ध्यतो धर्मस्य नित्यत्वे एकत्वे च लाघवम् कुत्र अस्ति? इदं मुक्तावल्याम् ईश्वरानुमाने तदेव न अर्थान्तरम् इत्यादि न अर्थान्तरम्। उपदेशलिङ्गक अनुमानं च एवं वेदः स्वतन्त्रपुरुषप्रणीतः वाक्यत्वात्
भरतवाक्यवत् अत्रापि लाघवादेकस्येव तत्र उपदेशलिङ्गकम् इति किमर्थम् इत्युक्ते तत्र शब्दविषये एतद् अर्थविषये उपदेशलिङ्गिकम् अनुमानं च एवं वेदः स्वतन्त्रपुरुषप्रणीतः तत्र किं हेतुः वाक्यत्वात् एवञ्च यत्र यत्र वाक्यत्वं तत्र तत्र स्वतन्त्रपुरुषप्रणीतत्वं कुत्र वाक्यत्वं विद्यते भारतवाक्ये स्वतन्त्रपुरुषप्रणीतत्वं विद्यते एवञ्च भारते तदेव किल भारते वाक्यत्वं विद्यते स्वतन्त्रपुरुषप्रणीतत्वमपि विद्यते एवञ्च वाक्यत्वं तावत् स्वतन्त्रपुरुषप्रणीतत्वव्याप्यं वाक्यत्वम् अवगतं वा वाक्यत्वं किं वाक्यत्वं कथमस्ति स्वतन्त्रपुरुषप्रणीतत्वव्याप्यं विद्यते एवञ्च व्याप्यं किम् अत्र वाक्यत्वमेव व्याप्येन कस्य अनुमानं भवति व्यापकस्य अनुमानं भवति एवञ्च व्याप्यं किं तत्र वाक्यत्वमेव वाक्यत्वं कुत्र विद्यते वेदेषु विद्यते एवञ्च वेदनिष्ठा वाक्यत्वरूपहेतुम् आदाय तादृशवेदे स्वतन्त्रपुरुषप्रणीतत्वम् अनुमीयते एवञ्च वेदः स्वतन्त्रपुरुषप्रणीतः वाक्यत्वात् भारतवाक्यवत् अत्रापि लाघवात् एवञ्च स्वतन्त्रपुरुषप्रणीत सत्यं वेदः एव तत्र पक्षः स्वतन्त्रपुरुषप्रणीतत्वम् अस्माभिः स्वीक्रियते अनेकस्वतन्त्रपुरुषप्रणीतत्वं स्वीक्रियताम् इति पृष्टे अत्रापि लाघवात् एकस्यैव आदिवक्तृत्वम् इति न व्यासकपिलादिना अर्थान्तरम् ननु पूर्वदा न अस्मदादिना अर्थान्तरम् इत्युक्ते तादृशकर्ता तावत् वयमपि भवेम इति पृष्टे वयम् इत्युक्ते तत्र बहवः भवेम बहून लाघवादि एकस्य अङ्गीकारे बहूनाम् अङ्गीकारे दोषः अस्मदादिना अर्थान्तरं न भवति तद्वत् व्यासकपिलादिना अर्थान्तरम् इत्युक्ते व्यासः वेदानां कर्ता भवतु कपिलः वेदानां कर्ता भवतु इत्युक्ते यदि व्यासः कर्ता तर्हि कपिलः किमर्थं कर्ता न भवेत् यदि कपिलः कर्ता कर्तृत्वेन अङ्गीक्रियते तर्हि व्यासः किमर्थं कर्तृत्वेन नाङ्गीकर्तव्यः इति तावत् पुनरपि क्लेशः यदि व्यासकपिलादि भिन्नः एकः कश्चन ईश्वरः कश्चन अङ्गीक्रियते तर्हि व्यासकपिलादिना अर्थान्तरस्य न सिद्धिः अर्थान्तरं नाम ईश्वरापेक्षया अन्यस्य पदार्थस्य वेदप्रणीतत्वेन सिद्धिः न भवति एतत् तावत् किम् उपदेशलिङ्गकम् अनुमानम् वेदः स्वतन्त्रपुरुषप्रणीतः वाक्यत्वात् भारतवाक्यवती इति अत्रापि लाघवाद् एकस्यैव आदिवक्तृत्वम् इति न व्यासकपिलादिना अर्थान्तरम् अथ सूत्रद्वयेन जगत्कर्तृत्वे भगवत्सूत्रद्वयेन किं जगत्कर्तृत्वे जगद्विद्यते तस्य कर्तृत्वम् अपि साधितं तस्य कर्तृत्वं कुत्र साधितं परमशिवे कर्तृत्वं साधितं भगवत्परशिवसिद्धिम् असहमानाः इत्युक्ते सूत्रद्वयेन जगत्कर्तृत्वे भगवत्परशिवसिद्धिं जगत्कर्तृत्वेन कस्य सिद्धिः भवति भगवत्परशिवस्य सिद्धिः भवति भगवत्परशिवः कथम् इदानीं सिद्धः जगत्कर्तृत्वेन सिद्धः तद् असहमानाः के ते चार्वाक बौद्ध क्षपणक निरीश्वर सांख्य पांचरात्रिकाः निराकृताः बुद्ध्याः सूत्रद्वयेन एतादृशसूत्रद्वयेन एते सर्वेपि जगत्कर्तृत्वेन भगवत्परशिवसिद्धिम् असहमानाः ये चार्वाकाः सन्ति चार्वाकानाम् इत्युक्ते चार्वाकानां जगत्कर्तृत्वमेव नास्ति जगद्देव ते अङ्गीकुर्वन्ति जगतः कर्तारं न पश्यन्ति अनुमानमेव नास्ति अतः कर्तृत्वं नाङ्गीकुर्वन्ति बौद्धाः चार्वाकाः बौद्धाः ते अपि किं जगत्कर्तृत्वेन ईश्वरं नाङ्गीकुर्वन्ति ईश्वरः कोऽपि नास्ति क्षपणकः तेपि निरीश्वरसङ्ख्याः तेषाम् अपि ईश्वरः कश्चन नास्ति किल
प्रकृतिः स्वयमेव कार्यं करोति निरीश्वरसङ्ख्यानां कृते। पाञ्चरात्रिकानां विषये तावत् प्रायः जगत्कर्तारं स्वीकुर्वन्ति, जगत्कर्तृत्वेन परमशिवं न स्वीकुर्वन्ति। अत एव तस्मिन् अंशे पाञ्चरात्राः निराकरणाः बोध्याः सूत्रद्वयेन इति समाप्तम्। अथ सूत्रद्वयेन पशुपदार्थः तद्विशेषणतया पाशपदार्थश्च प्रसाध्यते नेतितः।